वसुदेवसुतं देवं कंसचाणूरमर्दनं देवकी परमानन्दं कृष्णं वन्दे जगद्गुरुम्। ओम श्री परमात्मने नमः। श्रीमद्भगवद्गीता अथ दशमोऽध्यायः। श्रीभगवानुवाच भूय एव महाबाहो शृणु मे परमं वचः यत्तेऽहं प्रीयमाणाय वक्ष्यामि हितकाम्यया। न मे विदुः सूरगणाः प्रभवन्न महर्षयः अहमार्दिर्हि देवानां महर्षिणः च सर्वशः। यो मामजमनादिं च वेत्ति लोकमहेश्वरम् असम्मूढस्समर्थ्येषु सर्वपापैः प्रमुच्यते। बुद्धिरज्ञानमसम्मोहः क्षमा सत्यं दमः शमः सुखं दुःखं भवो भावो मयैव च। अहिंसा समता तुष्टिस्तपोदानयं यशो यशः। भयन्ति भावा भूतानां मत्त एव पृथग्विधाः। महर्षयः सप्त पूर्वे चत्वारो मनवस्तथा मद्भावा मानसा जाता येषां लोक इमा प्रजाः। एतां विभूतिं यंग योगैं च मम वो यो वेत्ति तत्त्वतः सो विकम्पेन योगेन युज्यते नात्र संशयः। अहं सर्वस्य प्रभवो मत्तः सर्वं प्रवर्तते इति मत्वा भजन्ते मां बुधा भावसमन्विता। मच्चिता मद्गतप्राणा बोधयन्तः परस्परं कथयन्तः क्षमान् नित्यं तुष्यन्ति च रमन्ति च। तेषां सततयुक्तानां भजतानां प्रीतिपूर्वकं ददामि यो बुद्धियोगं तैः येन मामुपयानि ते। तेषामेवानुकम्पार्थम् अहमज्ञानजन्तमः नाशयाम्यात्मभावस्थो ज्ञानदीपेन भास्वता। अर्जुन उवाच परं ब्रह्म परं धाम पवित्रं परं भवान् पुरुषं शाश्वतं दिव्यं आदिदेवं विभुमम्। आहुस्त्वानुमृषः सर्वे देवर्षि नारदस्तथा असितो देवलो व्यासः स्वयंकेव ब्रवीषि मे सर्वमेतद्धतं मन्ये यन्मां वदसि केशव। नहि ते भगवन् व्यक्तौ विदुर्देवा न दानवाः स्वयमेवात्मनात्मनौ वेत्थ त्वं पुरुषोत्तम। भूतभावेन भूतेश देवदेवे जगत्पते वक्तुर्मर्यस्य शेण दिव्या ह्यात्मविभूतयः। यामिर्विभूतिभिर्लोकान्
इस्मास्त्वं व्याप्य तिष्ठसि कथं विद्यामहं योगी त्वां सदा परिचिन्तयन् केषु केषु च भावेषु चिन्त्योऽसि भगवन्मया विस्तरेणात्मनो योगं विभूतिं च जनार्दन भूयः कथय तृप्तिर्हि शृण्वो नास्ति मे मृतम्। श्रीभगवानुवाच हन्तते कथयिष्यामि दिव्या ह्यात्मविभूतयः प्राधान्यतः कुरुक्षेष्ट नास्त्यन्तो विस्तरस्य मे। अहमात्मा गुडाकेश सर्वभूताशयस्थितः अहमादिश्च मध्यं च भूतानामन्त एव च। आदित्यानामहं विष्णुर्ज्योतिषां रविरश्मिमान् मरीचिर्मरुतामस्मि नक्षत्राणामहं शशि। वेदानां सामवेदोऽस्मि देवानामस्मि वासवः इन्द्रियाणां मनश्चिस्मि भूतानामस्मि चेतना। रुद्राणां शङ्करश्चास्मि वित्तेषो यक्षरक्षसां वसुनां पावकश्चास्मि मेरुशिखरी रामहम्। पुरोदसायं च मुख्यं मां विद्धि पार्थ बृहस्पतिं सेनानी माहं स्कन्दः सरसामस्मि सागरः महर्षिणां भृगुरहं गिरामस्म्येकमक्षरम् यज्ञानां जप यज्ञोऽस्मि सावर्णां हिमालयः अस्वस्थः सर्ववृक्षाणां देवर्षीणां च नारदः गन्धर्वाणां च चित्ररथः सिद्धानां कपिलो मुनिः उच्चैस्रवसमस्नानां विद्धि मामुदोद्भवम् ऐरावतं गजेन्द्राणां नराणां च नराधिपम्। आयुधानामहं व्रजन् धेनूनामस्मि कामधुक् प्रजनश्चास्मि कन्दर्पः सर्पाणामस्मि वासुकिः अनन्तश्चास्मि नागानां वर्णो यादसामहं पितॄणामर्यमा चास्मि यमः संयमतामहम्। प्रह्लादश्चास्मि दैत्यानां कालः कलयतामहं मृगाणां च मृगेन्द्रोऽहं वैनतेयश्च पक्षिणाम्। पवनः पवतामस्मि रामः शस्त्रभूतामहम् यशाणां मकरश्चास्मि श्रोतसामस्मि जाह्नवी। सर्गाणामादर्यन्तश्च मध्यं चैवाहमर्जुन अध्यात्मविद्या विद्यानां वादप्रवदतामहम्। अक्षराणामक्षरोऽस्मि द्वन्द्वः सामासिकस्य च अहमेवाक्षयः कालो धाताहं विश्वतो मुखः।
मृत्युः सर्वहरश्चाहम् उद्भवश्च भविष्यताम् कीर्तिः श्रीवाक्यनारीणाम् धृतिमेघा धृतिक्षमा बृहस्तां तथा साम्राईं गायत्री छन्दसामहम् मासानां मार्गशीर्षोऽहम् ऋतूनां कुसुमाकर धृतं छलतामस्मि तेजस्विनामहम् दयोऽस्मि व्यवसायोऽस्मि सत्वं सत्त्ववतामहम् पृथ्वीणां वायुदेवोऽस्मि पाण्डवानां धनञ्जय मुनिनामव्यहं व्यासं कविनामुशना कवि दण्डो दमयतामस्मि नीतिरस्मि जिगीषताम् मौनं चैवास्मि गुह्यानां ज्ञानवतामहम् यच्चापि सर्वभूतानां बीजं तदहमर्जुन न तदस्ति विना यस्तानु मया भूतं चराचरम् नास्तोऽस्ति मम दिव्यानां विभूतीनां परन्तप एव तुद्वेषतः प्रोक्तो विभूतेर्विस्तरो मया यद्यद्विभूतिमत्सत्त्वं श्रीमद्विजयतमेव वा तत्तदेवावगच्छं त्वं मम तेजोसम्भवम् अथवा बहुनैतेन किं ज्ञातेन तवार्जुन विष्टभ्याहमिदं यं कृत्स्नम् एकाशेन स्थितो जगत् ॐ तत्सदिति श्रीमद्भगवद्गीतासु उपनिषत्सु ब्रह्मविद्यायां योगशास्त्रे श्रीकृष्णार्जुनसंवादे विभूतियोगो नाम दशमोऽध्याय ॐ श्रीकृष्णार्पणमस्तु योगेशं सच्चिदानन्दं वासुदेवं व्रजप्रियं धर्मसंस्थापकं वीरं कृष्णं वन्दे जगद्गुरुं श्रीकृष्णं वन्दे जगद्गुरुम्।